रात्रिर्याति पुनः प्रकाश किरणैः सूर्य सरत्यंबरे स्नान प्रत्यवसान मेलन विधिर निद्रा ततो जायते ईर्ष्या द्वेष भयं मिथः परिजने नित्यं परिदृश्यते शर्वर्यां कृतकार्य शान्तमनसा कञ्चित् क्षणं चिन्तय सदा संस्कृतत्वं हि संरक्ष्य स्नान प्रत्यवसान कर्मलीनाः सुहृदः दर्शकाः एषा अहम् अभिनन्दनं करोमि सर्वेषां ऋचा ससुप्रभातं शर्वरीं यावत् सन्ततं हि शान्तमनसा कार्यसम्पादकाः प्रियाः दर्शकाः एषः नारायणदत्तः अहं नौमि सकलान् संस्कृतप्रियान् दर्शकाः शान्तमनसा ननु वयं यदा तिष्ठामः तदा अधिकम् अनुभवामः कथनस्य तात्पर्यम् अथ सुभाषितस्य स्वारस्यमपि अतः विना विलम्बम् अद्य अपि सुभाषितस्वारस्यमाप्तुं सरामः स्वीयं सुभाषितप्रभागं प्रति कामं कामयमानस्य यदा कामः समृद्ध्यते अधैवमपरः कामस्तृष्णा विद्यते बाणवत्। कामना करने वाले मनुष्य की एक कामना जब पूर्ण होती है तो दूसरी कामना उपस्थित हो जाती है। वस्तुतः तृष्णा बाण के समान तीक्ष्ण प्रहार करती है, अतः व्यक्ति को अधिक कामना या इच्छा नहीं करनी चाहिए। When one wish of a person who wishes is fulfilled, another wish appears. In fact, craving strikes as sharp as an arrow, so one should not wish or desire more. सम्यक सुभाषितात् पश्चात् साम्प्रतं वयं वर्धामहे अग्रिम प्रभागं प्रति। अथ दर्शकाः च जानन्ति अस्माकं यत् अग्रिमः प्रभागः अस्ति सप्रवाहं प्रवाहि वार्ता प्रस्तुतेः। तर्हि वार्तावलीम् अनवर्थिकाः प्रवाहि वार्ताः पश्यामः सक्रमम्। प्रधानमंत्री नरेंद्र मोदी प्रगतेः 42तमस्य संस्करणस्य उपवेशनस्य अध्यक्षतां कृत्वा 12 प्रमुखाः परियोजनाः समीक्षितवान्। अवधेयास्पदमस्ति यत् प्रगतिः सक्रियशासनाय यथासमयं कार्यान्वयनाय च सूचना संचार प्राविधिक्याधृतः बहुविधादर्शमञ्चः अस्ति, यत्र केन्द्रप्रशासनेन सह राज्यशासनानामपि सहभागिता भवति। प्रधानमंत्री नरेंद्र मोदी अन्ताराष्ट्रिय सहकारिता दिवसस्य अवसरे नवदिल्ल्यां 17 भारतीयं सहकारी सम्मेलनं सम्बोधितवान्। विभिन्नेषु मतेषु चर्चा, उपयुज्यमानानां सर्वोत्तमपद्धतीनां प्रदर्शनं, समक्षमागतेषु पन्थाह्वानेषु विमर्शः, अथ च भारतस्य सहकार्यान्दोलन विकासाय भविष्ये नीतिगतदिङ्निर्धारणम् अत्र प्रामुख्यम् अभजन्त। दिल्ली विश्वविद्यालयस्य शताब्दी समारोहस्य समापन कार्यक्रमं सम्बोधितवान् प्रधानमन्त्री नरेंद्र मोदी। प्रधानमन्त्रिणा उक्तं गतशताब्दीतः प्रतिभां, बौद्धिकं विकासं च सन्ततं संवर्धयितुम् अग्रेसरः अस्ति दिल्ली विश्वविद्यालयः इति। समान नागरिक संहिताम् आश्रित्य विनिर्मितया कार्मिक लोक प्रतिदेवना विधिन्याय सम्बद्धया संसदीय समित्या जुलाई मासस्य 3 दिनाङ्के विद्यायोगः विचारोपस्थापनाय आहूतः। इतः पूर्वम् आयोगेन समान नागरिक संहिताम् उद्दिश्य विभिन्न हितधारकाणां विचाराः आमन्त्रिताः। जम्मू कश्मीरस्य बालतल पहलगाम मार्गयोः वार्षिकी अमरनाथ यात्रा प्रारब्धा। बम बम भोले, हर हर महादेव इत्याद्युद्घोषैः समग्रं वातावरणं तत्रत्यं प्रतिध्वनितम् अभवत्। एतस्मिन् समये श्रद्धालवः अतीव उत्साहिताः दृष्टाः। 62 दिनानि यावत् जायमानाम् एतां यात्रां सफलां विधातुं प्रशासनपक्षतः यात्रिणां सुरक्षायै विशेषप्रबन्धाः प्रकल्पिताः सन्ति। संयुक्तराज्यामेरिकायाः शीर्षन्यायालयेन एकस्मिन् ऐतिहासिके निर्णये तत्रत्य विश्वविद्यालयेषु वर्णादिभेदाधारेण प्रवेशप्रक्रियायां रोधः प्रवर्तितः। राष्ट्रपतिः जो बाइडेन् इत्येषः निर्णयम् एतं सम्यक् न इति उक्तवान्। तावत् डोनाल्ड ट्रम्प इत्येषः शीर्षन्यायालयस्य निर्णयं समर्थितवान्।
भारतस्य प्रथितयशाः ओलिम्पिक् विजेता नीरजः चोपडाः नूतनं कीर्तिमानं रचितवान्। सः लुसाने डायमण्ड् लीग् इति पुरुषाणां कुन्तकक्षेपप्रतियोगितायाम् उत्कृष्टप्रदर्शनपुरस्सरं स्वर्णपदकं विजितवान्। भारतेन एशिया महाद्वीपीय कबड्डी चैम्पियनशिप इत्येतस्यां प्रतियोगितायां विजयश्रीः समर्जिता। प्रतियोगितायाः अन्त्यचक्रे भारतेन रोमाञ्चयुते द्वन्द्वे 24-32 इत्याङ्कान्तरालेन ईरानदलं पराजित्य सफलता अधिगता। ध्येयास्पदमस्ति यत् अष्टमवारं भारतेन एषा प्रतिष्ठिता प्रतियोगिता विजिता अस्ति। जगतः वार्ता वैविध्येन संक्षेपतः ननु प्रवाहि वार्ताभिः सुपरिचायिताः। यत्र प्रवर्धमानं भारतीयं यशः अपि समये समये वयं प्रसृतं पश्यामः। प्रस्तुतं भारतीयं यशः तु इतोपि प्रसारयति अस्माकं प्रधानमन्त्री। आम्, अत एव अद्य प्रधानमन्त्रिणः नरेन्द्र मोदिनः साम्प्रतिकदेशद्वय यात्राम् आश्रित्य सर्वत्र तदीय यशो विस्तारकं वृत्तविशेषं पश्यामः। श्रुति परंपरा इतिहासः च प्रमाणयति यदा यदा कश्चन मनस्वी तपस्वी यशस्वी वा भारत प्रतिनिधिः सन् विदेशं गतः तदा तदा सः महाजनः भारतस्य संस्कृतेः सुगन्धिं तत्र तत्र प्रसार्य प्रत्यागतः। एतस्मिन् एव क्रमे युगपुरुषत्वेन राराज्यते वैश्विकपटले सर्वथा ज्ञातः प्रतिष्ठितः च नेता अस्मत् प्रधानमन्त्री नरेन्द्रः मोदी। अनतिचिरमेव संयुक्तराज्य अमेरिकीयां मिश्रदेशीयां च राजकीय यात्रां सफलतापूर्वकं सम्पाद्य स्वदेशं प्रत्यागतः। नास्ति संशयः यत् स्वप्रयत्नेन दूरदर्शितया च विश्वं योगमयं कृतवान् प्रधानमन्त्री नरेन्द्र मोदी तदीय राजकीय यात्रान्तर्गतं संयुक्तराज्य अमेरिकां यदा प्राप्तः तदा लोकाः मार्गे तत्रत्य संसदि च अभिनन्दने मोदी मोदी इति जयघोषान् कुर्वन्तः दृष्टाः। राष्ट्रपतिः जो बाइडेन् इत्येषः जिल् बाइडेन् इत्येषा अपि सुहृन्मनसा तदीयं स्वागतं कृतवन्तौ। अत्रावसरे प्रधानमन्त्री मोदी संयुक्तराज्य अमेरिकीय संसदि अपि सम्बोधितवान्। तत्र सदनं सम्बोध्य मोदी तावत् प्रथमः प्रधानमन्त्री अभवत् येन संयुक्तराज्य अमेरिकीय संसद् द्विवारं सम्बोधिता। तत्र मोदिनः सम्बोधनानन्तरं सदस्याः उत्थाय करतलध्वनिना भारतप्रधानमन्त्रिणम् अभिनन्दितवन्तः। भारतसमुदायं सम्मिल्य व्हाइट हाउस इत्यत्र सः राजकीय भोजरूपं सम्माननम् अपि सम्प्राप्तवान्। संयुक्तराज्य अमेरिकायाः सफलयात्रानन्तरं मिस्रदेशस्य प्रथमराजकीय यात्रां कृतवान् प्रधानमन्त्री नरेन्द्र मोदी। तत्रत्य शीर्षनेतृत्वं सम्मिल्य मिस्रवास्तव्यान् भारतीयसमुदायं च मिलितवान्। मिस्रराजधान्यां कायरो इत्यत्र सः मिस्रराष्ट्रपतिम् अब्देल् फतेह् अल् सीसी इत्येतं सम्मिल्य विविधवार्तामपि कृतवान्। प्रधानमन्त्री नरेन्द्र मोदी भारतीयसंस्कृतिं परम्पराः भारतवीरान् च कथम् अपि न विस्मरति। अतः सः सर्वत्र प्रसिद्धिम् आदरं च प्राप्नोति। तत्र मोदी हेलियोपोलिस् राष्ट्रमण्डलयुद्धस्मारके हुतात्मभ्यः भारतवीरेभ्यः श्रद्धाञ्जलिं समर्पितवान्। सहैव विविधस्थलेषु प्रवासम् अपि कृतवान्। तत्रैव मिस्रदेशस्य सर्वोच्च राजकीय सम्माननेन अपि सम्मानितः अभवत् प्रधानमन्त्री नरेन्द्र मोदी। वस्तुतः अस्ति प्रधानमन्त्रिणः नरेन्द्र मोदिनः कौशलम् एतत्। यत्र कुत्रापि गच्छति स्वीयेन व्यवहारेण तत्रत्यान् जनान् आत्मीयान् करोति एव। एतादृशस्य व्यवहारकुशलस्य नरेन्द्र मोदिनः यदि जायते जयः तर्हि मोदी मोदी इति जयघोषः तु अस्ति कश्चन सामान्यप्रसङ्गः। वार्तावलीवृत्तं डीडी न्यूज़। अहो अखिलमपि विश्वं मोदीमयं जातम्। सत्यमेव प्रधानमन्त्रिणः वैदेशिकी या काचिदपि यात्रा राष्ट्राय सुमङ्गला
सर्व प्रकारेण आढ्यङ्करी सिद्ध्यति एव। सत्यमभिहितं ऋचे। दर्शकाः, अस्मदीयः त्रिज्या प्रभागः अपि ज्ञान विज्ञान क्षेत्रीयैः विद्वद्भिः सदा आढ्यङ्करः भवति एव। तावत् अद्य कः स्यात् त्रिज्या प्रभागीयः अतिथिविशेषः अस्माकः? अद्य वार्तावल्याः त्रिज्या प्रभागान्तर्गतम् अस्मदीयम् आतिथ्यं भजमाना अस्ति दिल्ली विश्वविद्यालयस्य संस्कृत विभागीया आचार्या प्रोफेसर मीरा द्विवेदी वर्या। राजस्थानस्य वनस्थली विद्यापीठस्य प्रबुद्धा छात्रा, छात्रप्रिया अध्यापिका, यस्याः पाठनकौशलं ज्ञानपूर्णाभिभाषणं च संस्कृतजगति सुप्रसिद्धमस्ति, यस्याः कुशलमार्गनिर्देशने अनेके छात्राः अनुसन्धानकार्याणि सम्पाद्य विद्यावारिध्युपाधिं प्राप्तवन्तः। आधुनिकमहिला संस्कृतनाटककार प्रभृतीनाम् अनेकेषां पुस्तकानां रचयित्री, वर्तमाने च दिल्ली विश्वविद्यालयस्य संस्कृतविभागे प्राध्यापिकात्वेन छात्राणां ज्ञानसंवर्धने संलग्ना साहित्यशास्त्रमर्मज्ञा डॉ मीरा द्विवेदी महाभागा अद्य वार्तावल्याम् अतिथित्वेन अस्माभिः सह साक्षात्कारार्थम् उपस्थिता अस्ति। नमस्कारः महोदये, वार्तावली कार्यक्रमे भवत्याः हार्दिकं स्वागतं करोमि। नमो नमः। महोदय, भवत्याः अध्ययनाध्यापनक्षेत्रं संस्कृतमस्ति। तावत् ज्ञातुम् इच्छामि यत् संस्कृताध्ययनं प्रति भवती कदा रुचिमती सञ्जाता? मदीया प्रारम्भिकी शिक्षा उत्तर प्रदेशस्थे लीलावतारस्य बालमुकुन्दस्य श्रीकृष्णस्य जन्मभूमौ लीलाभूमौ वृन्दावने अभवत्। तत्र श्रीमद्भिः स्वामी शरणानन्द महात्माभिः स्थापिते मानव सेवा संघ नामके आश्रमे बालिका बाल मन्दिरे बालिकानां निवासस्य व्यवस्था आसीत्। तत्रैव मम बाल्यकालः यातः। अतः शान्ते आश्रम वातावरणे आध्यात्मिक वातावरणे मम रुचि संस्कृते अध्यात्म विषयेषु समुत्पन्ना। महोदये, वनस्थली विद्यापीठतः दिल्ली विश्वविद्यालयं यावत् अध्यापन शिक्षणानुभवः भवत्याः अस्ति। तर्हि ज्ञातुमिच्छामि यत् द्वयोः संस्थानयोः अपि अध्यापनक्रमे भवती कीदृक्समाह्वानम् अनुभवति? उभयोः विश्वविद्यालयोः मध्ये भूयान् भेदः अस्ति। वनस्थली विद्यापीठं महिलानां कृते आवासीय विश्वविद्यालयः वर्तते, समग्रतया आवासीय विश्वविद्यालयः अस्ति। तत्र शिक्षकाः, अध्यापकाः, छात्राश्च सर्वे विद्यापीठ परिसरे एव निवसन्ति। अतः तेषां मध्ये आत्मीयः सम्बन्धः परिवारवत् भवति। परं दिल्ली विश्वविद्यालयः महासागरे एव वर्तते। अतः यदा कदा शिक्षाणां दायित्वं यत् किञ्चित् अस्ति तत् कक्षा अध्यापनेन सहैव पूर्यते। अर्थात् शिक्षक छात्रयोः मध्ये आत्मीय सम्बन्धस्य अल्पता अस्ति। अल्पता अस्ति। अस्य कारणमस्ति यत् विश्वविद्यालये दिल्ली विश्वविद्यालये छात्राणां संख्या अपि भूयसी वर्तते। तद् अनुपाते शिक्षकाणां संख्या स्वल्पतरा अस्ति। महोदये, भवती साहित्यशास्त्रे पारङ्गता अस्ति। एतत् तु सकलमपि संस्कृतजगत् जानाति एव। साहित्यशास्त्रस्य अध्ययनाय कथम् इतोपि रुचिः वर्धितुं शक्यते? आम्, साहित्यं स्वभावतः सरसम् अस्ति। सरस विषयः अस्ति, रुचिकर विषयः अस्ति। परन्तु अध्यापन दृष्ट्या कक्षायां प्रायः सैद्धान्तिक पक्षस्य अध्यापनम् एव मूलतः प्रचलति इति न्यूनता वर्तते अस्माकं शिक्षा व्यवस्थायाः इति मदीया मान्यता वर्तते। अतः छात्राणाम् अधिकाधिकं कक्षायां सक्रियता वर्धेत इति उपायः, तदर्थं प्रयासः करणीयः। उदाहरणार्थं यदा नाटकस्य अध्यापनं कक्षायां प्रचलति तदा लोकजीवनस्य काचित् दैनन्दिनी या घटना भवति
तया घटनया योजयित्वा अध्यापनीयम्। एवमेव संवादानां योजना कथं क्रियते, कथं तस्य लेखनस्य अभ्यासः कर्तुं शक्यते। अतः मौलिकप्रतिभायाः विकासस्य अवसरः अपि कक्षायाम् एव दातव्यः। पाठनकाले, पद्यानां पाठनकाले विशेषतः यतिगतिरूपेण श्लोकानां पाठः अपि कक्षे छात्राणां रुचिवर्धनाय पर्याप्तं भविष्यति इति अहं मन्ये। एवं च यदा कदा न तु सर्वदा छात्राणां स्थिति अध्यापक भूमिकायामपि करणीया। अतः कक्षे अध्यापनस्य अवसरः दातव्यः। तर्हि तेषां रुचिः शनैः वर्धिष्यते। अन्यच्च संस्कृताध्यापनं रुचिपूर्णं भवेत्। एतत्तु बहु रुचिकरं भविष्यति। साहित्यं समाजस्य दर्पणः इति विदुषां मतम्। अत्र साहित्यशास्त्रस्य सामाजिकपरिदृश्ये, विशेषतः आधुनिकपरिदृश्ये किं योगदानं भवितुमर्हति, एतत् ज्ञातुम् इच्छामि। यथार्थम् उक्तवती भवती यत् साहित्यं समाजस्य दर्पणं। तत्र सामाजिक जीवनं प्रतिबिम्बितं भवति। साहित्यसर्जना स्वोद्देश्य प्रक्रिया अपि वर्तते। साहित्यशास्त्रकारैः साहित्यरचनायाः उद्देश्यानि प्रतिपादितानि। अतः केवलं मनोरञ्जनं साहित्यस्य उद्देश्यं नैव भवति। वयं पश्यामः यत् रामायण महाभारतादीनां रचना सहस्राब्दी प्राक् अभवत्, परम् अद्यापि तेषां जनजीवने प्रभावः वर्तते। जनमानसे स्थायीरूपेण प्रभावः तेषां दृश्यते। अतः जनाः कथयन्ति रामादिवद् वर्तितव्यं न रावणादिवद् इति। अतः आचरणस्य परिष्करणम् अपि रचनाकारस्य दायित्वं भवति, न केवलं मनोरञ्जनं। यतोहि यद् गीता यथा कथयति यद् आचरति श्रेष्ठस्तत् तथैवेतरो जनः। अतः रचनानां नायकः जीवने जनजीवने प्रभावं पातयति। अतः तत् सर्वं मनसि कृत्वा एव रचनाकारः रचनाकर्मणि प्रवृत्तः भवति। आमां सत्यं। भवती आधुनिक महिला संस्कृत नाटककार इत्याख्यं पुस्तकं रचितवती। तदर्थं भवत्या पुरस्कारः अपि अर्जितः। तर्हि ज्ञातुम् इच्छामि यत् आधुनिक संस्कृत नाटककारे महिलानां कीदृशी भूमिका अस्ति? या महिलाः वेदकाले वेदऋचाणां कर्त्री आसीत्, सा कुत्र गता? तर्हि मदीय शोधकार्ये 13 नाट्यकर्तॄणां शताधिकरचनानां सर्वेक्षणं समीक्षणं वर्तते। अस्तु। यथा रमा चौधरी 25 बृहत् नाटकानां संरचनां कृतवती। एवमेव लीलाराव चौधरी महाभागया 24 एकाङ्करूपकाणां रचना कृता। एवं अनेक रचनाः अत्र सन्ति। यस्मिन् देशस्य महापुरुषाणां जीवनाङ्कनं वर्तते। काश्चन रचनाः काल्पनिक्यः अपि सन्ति। एवं तर्हि साम्प्रतं वक्तुं शक्यते यत् महिला नाटककाराणां, संस्कृत महिला नाटककाराणां भूमिका वर्धमाना अस्ति। वर्धमाना वर्तते। मयापि एकं काश्मीर क्रन्दनम् इति नामकं रचना मया प्रणीता। अत्र काश्मीरस्य याः समस्याः मया दृष्टा, सौभाग्यतः मह्यं बहुधा काश्मीर यात्रायाः अवसरः लब्धः। तत्र तु मम पतिदेवः भारत तिब्बत सीमा पुलिस बले नियुक्तः आसीत्। तदा अहं बहुधा गतवती। याः समस्याः तत्र दृष्टा मया, तासां सर्वासाम् अङ्कनं 5 एकाङ्करूपकेषु कृतं। तेषां सङ्ग्रहः एव काश्मीर क्रन्दने वर्तते। अस्माकं दर्शकानां कृते अथ संस्कृतं प्रति रुचिमतां छात्राणां कृते भवत्याः कः सन्देशः भविष्यति? आम्, बहु समीचीनः प्रासङ्गिकः प्रश्नः अस्ति।
अध्यापनकाले मया दृष्टः यत् छात्राणां रुचिः, छात्राणां दृष्टिः परीक्षा केन्द्रिता भवति। संस्कृताध्ययने तु पूर्णं समर्पणम् अपेक्षितं वर्तते। सत्यं। तो तर्हि यः पाठ्यक्रमः निर्धारितः सः समग्रतया सेवनीय अभ्यसनीयश्च। परीक्षा केन्द्रिता दृष्टिः तु तात्कालिक भवति। तेन न तु संस्कृतस्य नैव स्वकीयस्य कल्याणं भवितुं शक्यते। अतः जानीमः अनभ्यासे विषं विद्या। अतः सर्वप्रथमं तु अहम् इदं कथयितुम् इच्छामि यत् समग्रतया समर्पणेन कक्षायां स्वाध्याये च निष्ठया प्रवर्तितव्यम्। अन्यच्च नियमितं संस्कृतस्य वार्ताः, वार्तावली कार्यक्रमः अवश्यं श्रोतव्याः, दर्शनीयाश्च इति मम सन्देशः सर्वेषां छात्राणां कृते वर्तते। बहु शोभनं महोदय। संस्कृतं, संस्कृतसाहित्यं च प्रति भवत्याः सम्प्रेरकान् विचारान् श्रुत्वा अस्माकं दर्शकाः, संस्कृताध्ययने लग्नाः छात्राः लाभान्विताः भविष्यन्ति इति मे विश्वासः। वार्तावली कार्यक्रमाय भवत्या समयः प्रदत्तः। वार्तावली पक्षतः तदर्थम् अहं भवत्यै भूरिशः धन्यवादान् प्रकटयामि। नमस्कारः। भवत्या कृते अपि अहं धन्यवादान् वितरामि। बहु सम्यक्। साहित्य सांसारिकेभ्यः नूनं प्रतीयेत साक्षात्कारः एषः हृदयाह्लादकरः। मन्ये मीरा साहित्ययोः सम्बन्धः तु पूर्वतः अद्यावधि अपि सर्वैः कर्णगोचरी क्रियते। आम्, तदानीन्तनकाले अपि मीरा स्वीय रसाप्लावितैः गीतैः रसाधीश्वरं कृष्णमेव स्मरति स्म। आम्, भवती अपि अधुना काव्यरसे मग्ना इव प्रतिभाति। मीरामेव स्मरति उत वा गीतमपि? कः खलु संस्कृतगीतानां शृङ्खलां शक्नोति विस्मर्तुं? न कश्चन अपि। दर्शकाः, प्रत्यग्रम् अस्माकं स्पर्धागीतं वयं पुनः सव्याजं स्मारयामः। एतदस्ति गीतम्। एतस्य गीतस्य गेयतानुकूल मौलिकानुवादः अस्मभ्यं दिनद्वयाभ्यन्तरे प्रेषणीयः। अथ स्पर्धा परिणामः च अग्रिमाङ्के घोषयिष्यते। तर्हि शीघ्रमेव गीतानुवादस्य स्वीया प्रतिलिपिः प्रेषणीया अस्ति सर्वैः संस्कृतप्रियैः, यतः अल्पकालः एव अस्ति अवशिष्टः। एतदङ्कस्य अल्पकालिकः समयः अपि अस्मान् निर्दिशति यत् विरामः स्वीकरणीयः अस्माभिः इति। अस्तु दर्शकाः, आगामि सप्ताहे पुनरागमिष्यामः पुनर्दर्शनाय। अस्तु अधुना नमो भवद्भ्यः, नमो वश्च। सूर्यस्पर्धि किरीटमूर्ध्वतिलक प्रोद्भासि भालान्तरम् कारुण्याकुलनेत्रमार्द्रहसितोल्लासं सुनासापुटम् गण्डोद्यं मकराभकुण्डलयुगं कण्डोज्ज्वलकौस्तुभं त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे। केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्गित श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारि पङ्केरुहां काञ्चि काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम्। त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यदुर्यादपि
त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो